अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य महाराष्ट्रराज्यस्य चिमूर, सोलापुर, पुणे इत्येतेषु स्थानेषु कुर्यात् निर्वाचनप्रचारम्। अमितशाहः झारखण्डराज्यस्य अनन्तरं महाराष्ट्रराज्ये प्रचाराभियानं सम्भालयेत्। जेपी नड्डा इत्यसौ अपि झारखण्डराज्ये दृश्येत प्रचाररतः। महाराष्ट्रराज्ये राहुल गांधी, उद्धव ठाकरे, शरद पवार इत्येतान् समेत्य महाविकास आघाड़ी संयुत्याः नेतारः कुर्युः निर्वाचनप्रचारम्। झारखण्डराज्ये अपि द्वितीयचरणनिर्वाचनाय झारखण्ड मुक्तिमोर्चा इत्येतत् दलं समेत्य अन्यानि दलानि अपि कुर्युः शक्तिप्रदर्शनम्। निर्वाचनकाले आरक्षणविषयकाः आरोप-प्रत्यारोपाः समक्षम् आगम्यमानाः सन्ति। प्रधानमन्त्री उक्तवान्, नेहरूतः राजीव गान्धिं यावत् एतस्य परिवारविशेषस्य सर्वेपि जनाः आरक्षणविरोधिनः आसन्। दिल्ल्याम् अद्य अन्तः प्राशासनिकस्य रशिया भारतीयायोगस्य 25तमम् उपवेशनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अथ रशिया देशस्य प्रथमः उपप्रधानमन्त्री कुर्याताम् उपवेशने सहाध्यक्षताम्। सूत्राणाम् अनुसारेण ट्रम्प इत्यसौ संयुक्तराज्यामेरिका देशे स्वीयं विश्वासपात्रं माइक वॉल्ट्ज इत्येतं राष्ट्रिय सुरक्षा परामर्शदातृरूपेण चितवान्। नेशनल गार्ड इत्यत्र कर्नल पदासीनः अवर्तत वॉल्ट्ज इत्यसौ। वार्ताः विस्तरेण। महाराष्ट्रराज्ये आयोजयिष्यमाणाय विधानसभा निर्वाचनाय प्रचारः चरमं स्पृशति। विभिन्नराजनीतिकदलानां नेतारः मतदातॄणां समर्थनम् उद्दिश्य राज्ये प्रचारं समाचरन्ति। तावत् प्रचारक्रमे एतस्मिन् भाजपादलस्य वरिष्ठप्रचारकेषु अन्यतमः प्रधानमन्त्री नरेन्द्र मोदी महाराष्ट्रे अनुक्रमं प्रचारं करोति। असौ अद्य महाराष्ट्रे विशालं जनसभात्रयं सम्बोधयेत्। सर्वादौ प्रधानमन्त्री नरेन्द्र मोदी चिमूर स्थले, ततः अनन्तरं सोलापुर, पुणे इति स्थलयोः महायुति प्रत्याशि समर्थने जनमतस्य अभियाचनां कुर्यात्। ध्येयं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः गते 5 दिवसाभ्यन्तरे एषा तृतीया महाराष्ट्रयात्रा अस्ति। तावत् महाराष्ट्रराज्यस्य सर्वेभ्यः 88,200 विधानसभासनेभ्यः नवम्बर मासस्य 20 दिनाङ्के मतदानम् अनुष्ठितं भविष्यति। परिणामाः च नवम्बर मासस्य 23 दिनाङ्के घोषयिष्यन्ते। विदितमेव यत् श्री स्वामिनारायण मन्दिरम् आबहोः कालात् जनानां सामाजिकाध्यात्मिककेन्द्रत्वेन ख्यातम् अस्ति। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी गतदिने गुजरात राज्यस्य वडताल स्थितस्य श्री स्वामिनारायण मन्दिरस्य 200तमवर्षपूर्तिसमारोहे दृश्यश्रव्यपरान्तर्जालमाध्यमेन सहभागितां समाचरितवान्। स्वीये सम्बोधनक्रमे प्रधानमन्त्री उक्तवान् यत् भगवतः स्वामिनारायणस्य प्रेरणया भारतं पुनर्जीवितं जातमिति। भगवान स्वामीनारायण ने हमें, उस कालखंड के सभी संतों ने हमें नई आध्यात्मिक ऊर्जा तो दी ही, उन्होंने हमारे स्वाभिमान को जगाया, हमारी पहचान को पुनर्जीवित किया। इस दिशा में शिक्षापत्री और वचनामृत का योगदान बहुत बड़ा है। उनकी शिक्षा को आत्मसात करना, उसे आगे बढ़ाना, ये हम सबका कर्तव्य है। मुझे खुशी है कि वडताल धाम आज इसी प्रेरणा से मानवता की सेवा और युग निर्माण का बहुत बड़ा अधिष्ठान बन चुका है।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुः त्रिदिनात्मिकीं यात्रामुद्दिश्य दादरा नगर हवेली दमन दीव इति स्थलद्वयं गच्छेत्। स्वीये यात्राक्रमे राष्ट्रपतिवर्या अद्य अर्थात् नवम्बर मासस्य 12 दिनाङ्के दमनस्थले स्थिते प्राशासनिकाभियान्त्रिकी विद्यालयं गच्छेत्। ततः अनन्तरम् असौ श्वः नमो मेडिकल एजुकेशन एंड रिसर्च इंस्टीट्यूट इति संस्थानं गमिष्यति। तत्र विभिन्नानां शैक्षणिकसंस्थानां छात्रैः शिक्षकैः च समं संवादं करिष्यति। ततः पश्चात् राष्ट्रपतिः जाण्डा चौक इति विद्यालयस्य उद्घाटनं करिष्यति अथ सिलवासा स्थले एव एकं सार्वजनिकसमारोहं सम्बोधयिष्यति। उपराष्ट्रपतिः जगदीप धनखडवर्यः, रक्षामन्त्री राजनाथ सिंहः अथ केन्द्रीयमन्त्री भाजपा इति दलस्य राष्ट्रियाध्यक्षः च जेपी नड्डाः दिल्ल्यां पौड़ी गढ़वालतः भाजपा सांसदस्य अनिल बलूनी इत्येतस्य आवासे आयोजिते इगास इति कार्यक्रमे सहभागितां समाचरितवन्तः। ध्येयं यत् भाजपादलस्य सांसदाः प्रतिवर्षम् एतत् पर्व आचरन्ति, परम् ऐषमः समारोहे प्रधानमन्त्रिणः सम्मेलनेन एषः कार्यक्रमः भूयोऽपि महत्त्वपूर्णः सञ्जातः। अन्तःराज्यपरिषदः स्थायी समितेः नवाध्यक्षत्वेन केन्द्रीयगृहमन्त्रिणः अमितशाहस्य नाम प्रस्तुतम् अस्ति। समितेः उद्देश्यं देशे अन्तःराज्यीयप्रकरणानां समाधाने समन्वयस्य प्रभावशीलतायाः च समेधनम् अस्ति। एतस्यां समित्यां 12 सदस्याः सन्ति, ये हि खलु केन्द्रराज्ययोः सम्बद्धप्रकरणानि अन्तःराज्यपरिषदि विचारार्थं प्रस्तुतेः प्राक् संशोधयिष्यन्ति। परिषदः परामर्शानुगुणं समानीतानां निर्णयानां कार्यान्वयनस्य निरीक्षणम् अथ अध्यक्षस्य उत परिषद्द्वारा सन्दर्भितानाम् अन्येषामपि प्रकरणानां विचारं करिष्यन्ति। केन्द्रीय गृह सहकारिता मन्त्रिणः अमितशाहस्य अध्यक्षतायाम् एकम् उच्चस्तरीयं समित्युपवेशनं सम्पन्नम्। एतस्मिन् हि उपवेशने छत्तीसगढ़, ओडिशा, पश्चिमबंगाल राज्येभ्यः सपाद-सप्तशतकोट्यधिकराशिसमन्विताः 3 परियोजनाः अनुमताः जाताः। राज्येषु अग्निशमनसेवानां विस्तरः, आधुनिकीकरणं च इत्येतस्याः योजनायाः अन्तर्गतम् एतत् सर्वमपि अनुमतं जातम्। गतदिने भारतदेशः नूतनं मुख्यन्यायाधीशं प्राप्नोत्। गतदिने मुख्यन्यायाधीशत्वेन शपथग्रहणम् अकरोत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः संजीव खन्ना वर्यं देशस्य 51तम मुख्यन्यायाधीशत्वेन शपथं प्रत्यज्ञापयत्। राष्ट्रपतिभवने एषः समारोहः आयोजितं गतः। अवधेयं यत् न्यायमूर्तिः संजीव खन्ना इत्यसौ अधुना आगामि वर्षस्य मे मासस्य 13 दिनाङ्के एतस्मात् पदात् सेवानिवृत्तः भविष्यति। तावत् कांग्रेस दलाध्यक्षस्य मल्लिकार्जुन खड़गे इत्येतस्य साधूनां सन्यासिनां सनातनधर्मस्य च विरुद्धं कथनम् आलक्ष्य उत्तरप्रदेशस्य उपमुख्यमन्त्री ब्रजेश पाठकः कांग्रेस दलं भृशं निन्दितवान्। असौ उक्तवान् यत् सनातनधर्मे प्रहारकरणं तु कांग्रेस दलस्य पुरातनः इतिहासः अस्ति। असौ एतदपि उक्तवान् यत् सनातनधर्मावलम्बिनः साधवः सन्यासिनः वा कानि वस्त्राणि धारयेयुः इत्यत्र कांग्रेस दलीयः परामर्शः सर्वथा अनपेक्षितः भवति। उत्तराखंड राज्यस्य मुख्यमंत्री पुष्कर सिंह धामी इत्येषः हर की पौड़ी इति हरिद्वारे आयोजिते गंगादीप महोत्सवे सहभागं कृतवान्। असौ मातुः गंगायाः पूजायां गंगा आरती इत्येतस्मिन् अपि सम्मिल्य प्रदेशस्य सुख समृद्धेः कामनां कृतवान्। कार्यक्रमे भव्यं वायवीयं ड्रोन प्रदर्शनम् अपि आयोजितं गतम्। मुख्यमंत्री उक्तवान् यत् प्रधानमंत्री नरेन्द्र मोदी 21 शताब्द्याः तृतीयं दशकम् उत्तराखण्डस्य दशकम् उक्तवान् आसीत्। एतदनु एव भाजपा प्रशासनं राज्यस्य उत्कर्षतायै प्रतिक्षणं समर्पितम् अस्ति।
उत्तरप्रदेशस्य अमेठीति स्थलस्य गौरीगंज आसनात् समाजवादी पार्टीति दलस्य विरोधिविधायकः राकेश प्रताप सिंहः अयोध्याधाम यावत् पदयात्रां समारब्धवान्। राकेश प्रताप सिंहस्य नेतृत्वे सहस्रशः भक्ताः अयोध्यादर्शनार्थं पदयात्रां समाचरन्ति। एतस्याः यात्रायाः आरम्भः सन्तैः कृतेन वैदिकमन्त्रोच्चारपुरस्सरं सञ्जातः। रूस देशस्य प्रथमः उपप्रधानमन्त्री डेनिस मन्टुरोव इत्येषः अथ विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां व्यापार प्रविधि आर्थिक सांस्कृतिक सहयोगे भारत रूस अन्तः प्राशासनिकायोगस्य 25तमे उपवेशने सहभागितां समाचरेताम्। एतस्मिन् उपवेशने भारतपक्षतः रूस देशेन समं वर्धमानाः द्विपक्षीय व्यापारादिविषयाः चर्चिष्यन्ते। संयुक्तराज्यामेरिका देशस्य नवनिर्वाचितः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः माइक वाल्ट्ज इत्येतं स्वीयं राष्ट्रियसुरक्षापरामर्शदातृरूपेण नियुक्तवान्। सूत्राणाम् अनुसारेण एषा सूचना अधिगता अस्ति। राष्ट्रियसुरक्षापरामर्शदातृभूमिकायां वाल्ट्ज इत्यसौ अनेकान् भूराजनीतिकसङ्घर्षान् सम्मुखीकुर्यात्। एतेषु सङ्घर्षेषु यूक्रेन रशिया अथ इस्राएल हमास युद्धे सम्मिलिते स्तः। फ्लोरिडा इत्यतः रिपब्लिकन दलीयः सांसदः वाल्ट्ज इत्यसौ तालिबान विरुद्धं कठोरं कार्याचरणं कृतवान् आसीत्। नेशनल गार्ड इत्यत्र कर्नल पदासीनः अवर्तत। वाल्ट्ज इत्यसौ एतदपि अस्ति अवधेयम्। संसदीय निर्वाचने विजयं प्राप्तवान् डॉक्टर नवीन रामगुलामः मॉरिशस देशस्य अग्रिमः प्रधानमन्त्री भविष्यति। तावत् निवर्तमानः प्रधानमन्त्री प्रविन्द कुमार जगन्नाथः निर्वाचने स्वीयं पराजयं स्वीकृतवान्। रविवासरे मॉरिशस देशे संसदीय निर्वाचनाय मतदानं समाचरितम् आसीत्। तावत् प्रधानमन्त्री नरेन्द्र मोदी संसदीय निर्वाचने ऐतिहासिकं जयम् आलक्ष्य डॉक्टर नवीन रामगुलाम इत्येतस्मै शुभकामनाः प्रदत्तवान् अथ तं भारतम् आगन्तुम् आमन्त्रितवान्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।